श्री गणेशाय नमः। ओम विष्णवे नमः। श्री दशावतार स्तोत्र में आज हम श्री मत्स्य स्तोत्र सुनने जा रहे हैं। श्री मत्स्य स्तोत्रम नूनं त्वं भगवान् साक्षात् हरिनारायणो व्ययः अनुग्रहाय भूतानां धत्से रूपं जलोकशां। नमस्ते पुरुषश्रेष्ठ स्थित्युत्पत्त्यप्ययेश्वर भक्तानां नः प्रपन्नानां मुख्यो ह्यात्मगतिर्विभो। सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छाम्यदो रूपं यदर्थ भवता धृतं न तेरविन्दाक्षपदोपसर्पणं मृषा भावे सर्वसुहृत्प्रियात्मनः यथेतरेषां पृथगात्मना सतां मदिदृशो यद् वपुर्भूतं हीनः। इति श्रीमद्भागवते चतुर्विंशतितमे अध्याये मत्स्यस्तोत्रं। श्रीकृष्णचन्द्रदेव की जय। श्री गणेशाय नमः। श्री विष्णवे नमः। श्री कूर्मस्तोत्रम नमामते देवपदारविन्दं प्रपन्नतापोपशमातपत्रं यन्मूलकेतायतयोज्जसोरु संसारदुःखं बहिरुत्सि क्षिपन्ति धातर्यदस्मिन् भव ईश जीवास्तापत्रयेणोपहतान् शर्म आत्मन्न लभन्ते भगवंस्तवाङ्घ्रि छायां सविद्यामत आश्रयेम मार्गन्ति यत्ते मुखपद्मनीडे छन्दत्सुपर्णे ऋषयो विविक्ते यशा घमर्षो दशरीध्वरायाः पदं पदं तीर्थपदः प्रपन्नाः यच्छ्रद्धया श्रुतवत्या च भक्त्या संरुज्यमाने हृदयेवधाय ज्ञानेन वैराग्यबलेन धीरा व्रजेम तत्तेन्द्रिसरोजपीठं विश्वस्य जन्म स्थितिसंयमार्थे कृतावतारस्य पदाम्बुजं ते व्रजेम सर्वे शरणं यदीश स्मृतं प्रयच्छत्यभयं स्वपुंसां यस्यानुबन्धे सति देहगेहे ममाहमित्युद दूराग्रहाणां पुष्यां सुदूरं वशतोऽपि पुर्या भजेम तत्ते भगवन्पदाब्जं तान्वा असद्भक्तिभिरक्षिवीर्ये पराहृतान्तर्मनशः परेश यथो न पश्यन्त्युरुगाय नूनं ये ते पदन्यासविलासलक्ष्म्या पानेन ते देव कथासुधायाः प्रवृद्धभक्त्या विशदाशयाये वैराग्यसारं प्रतिलभ्य बोधं यथा जसान्वी युरुकुण्ठतीक्ष्णं तथा परे चात्मसमाधियोगबलेन जित्वा प्रकृतिं बलिष्ठां त्वामेव धीरा पुरुषं विशन्ति तेषां श्रमस्वान्न तु सेवयाति तत्ते वयं लोकशिश्रूक्षयाच्छ याद्य त्वयानुसृष्टा स्त्रिभिरात्मभिः स्म सर्वे वियुक्ताः स्वविहारतन्त्रं न शक्नुमस्तत्प्रतिहर्तवेति यावद् बलिं तेज हरामकाले यथा वयं चान्नमदाम यत्र यथोभयेषां तैमे हि लोका बलिं हरन्तो न मदन्त्यनुहाः त्वं नः शूराणामसि सान्वयानां कुटस्थ आद्यः पुरुषः पुराणः त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां मादधेजः ततो वयं सत्प्रमुखावद् यदर्थे बभूविमात्मन् करत्वाम किं ते त्वं नः स्वचक्षुः परिदेहि सत्या देवक्रियार्थे यदनुग्रहाणाम्। इति श्रीमद्भागवते कूर्मस्तोत्रम् अर्पणम् अस्तु। श्री गणेशाय नमः। श्री कृष्णचन्द्रदेव की जय। श्रीवराहस्तोत्रम ऋषयौ चुः जितं जितं ते जितयज्ञभावना त्रयं तनुं स्वां परिधुन्वते नमः यद्रोमगर्तेषु निलील्युरध्वराः तस्मै नमः कारणसुकराय ते रूपं तवेतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दासि यस्य त्वचि बर्हिरोमस्वाज्यं दृशि त्वङ्घ्रिषु चात्रुहोत्रम् सुकृतु आसीत् स्त्रुवै सनाशयोरिडोदरे चंसाः कर्णरन्ध्रे प्रासित्रमास्ये ग्रशने ग्रहास्तु ते यच वर्णन्ते भगवन्नग्निहोत्रं
दीक्षानुजन्मोपसदः शिरोधरं त्वं प्रायणीयो दयनीयद्रंष्ट जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतोः स्वभावसथ्यं चितयोस्थवो हि ते सोमस्तुरेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्यागुरुवे नमो नमः दंष्ट्राग्रकोट्या भगवंस्त्वया धृता विराजते भूधरभुस्सभूधरा यथा वर्णानि सरतोदता धृता मतङ्गजेन्द्रस्य च पत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ तदा धृतेन ते चक्कास्ति शृङ्गो दढगनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयेनां जगतां स्तुत्सां लोकाय पत्नीमसिमातरं पिता विधेम चास्ये नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधाः कः श्रद्धधीत्यान् तमस्तव प्रभो रसां गताया भुव उद्विबर्हण न विस्मयोऽसौ त्वयि विश्वविस्मये यो मायदेयेदं ससृजेति विस्मयं विधुन्वतावेदमयं निजं वपु जनस्तपः सत्यनिवासिनो वयं सटाशिखोद्धृत शिवाम्बुबिन्दुभिः विमुज्यमाना भृशमीशपाविताः सवेव भ्रष्टमतिस्तवेशते यः कर्मणा पारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विदेहिशम् इति श्रीमद्भागवते महापुराणे तृतीयस्कन्धे श्रीवराह प्रादुर्भावो नाम त्रयोदशोऽध्यायः। श्रीकृष्णचन्द्रदेवकी जय नमः। श्रीकृष्णचन्द्रदेव की जय। श्रीवामनस्तोत्रम् अदितिरुवाच यज्ञेश यज्ञपुरुषाच्युततीर्थपाद तीर्थस्रवश्रवण मङ्गलनाम मधेय आपन्नलोकवृजिनोपशमोदाध्यसंनः कृधीश भगवन्नसि दीननाथ विश्वाय विश्वभवन स्थितिसंयमाय स्वैरं गृहीतपुरुषशक्तिगुणाय भूम्ने स्वस्थाय सस्वदुप बृहन्ति पूर्णबोध व्यापादितात्मतमसे हरये नमस्ते आयुः परं वपुरभीष्टमतुल्यलक्ष्मीर्ध्यो भूरसा सकलयोगगुणास्त्रिवर्गः ज्ञानं च केवलमनन्त भवन्ति तुष्टा त्वत्तो नृणां किमु सपत्नजयादिराशि। श्रीमद्भागवते श्रीवामनस्तोत्रम् अर्पणमस्तु। श्रीकृष्णचन्द्र देवकी। श्री गणेशाय नमः। श्रीकृष्णचन्द्रदेव की जय। श्रीकृष्णस्तोत्रम् अक्रूरुवाच नतोऽस्म्यहं त्वाखिलहेतुहेतुं नारायणं पुरुषमाद्यमव्ययम् यन्नाभिजात दरविन्दकोशात् ब्रह्मा विराशीध्यत एष लोकः भुस्तोऽयमग्निः पवनः खमादिर्महानजादिर्मन इन्द्रियाणि सर्वेन्द्रियार्था विबुधाश्च सर्वे ये हेतवस्ते जगतोऽङ्गभूताः नेते स्वरूपं विदुरात्मनस्ते यज्ञादयो नात्मतया गृहीताः जोऽनुबद्धः सगुणैरजाया गुणात् परं वेद न ते स्वरूपं त्वां योगिनो यजन्त्यद्धा महापुरुषमीश्वरं साध्यात्मं साधिभूतं च साधिदेवं च साधवः त्रया च विद्या केचित्त्वां वेतानि काद्विजा यजन्ते वितर्तेर्यज्ञैर्नानारूपामराख्ययाः एके त्वाखिलकर्माणि सन्न्यस्योपशमं गताः ज्ञानिनो ज्ञानयज्ञेन यजन्ति ज्ञानविग्रहम् अन्ये च संस्कृतात्मानो विधिना विहितेन ते यजन्ति तन्मयास्त्वां वै बहुमूर्तेकमूर्तिकं त्वामेवान्ये शिवोक्तेन मार्गेण शिवरूपिणं ब्रह्माचार्यविभेदेन भगवान् समुपासते सर्व एव यजन्ति त्वां सर्वदेवमहेश्वरं येऽप्यन्यदेवता भक्ता यद्यप्यन्यधिय प्रभो यथाद्रिप्रभवा नद्यः पर्जन्यापुरितः प्रभो विशन्ति सर्वतः सिन्धु तद्वतां गतयोऽन्ततः सत्वं रजस्तम इति भवतः प्रकृतेर्गुणाः तेषु हि प्राकृतः प्रोता आब्रह्मस्थानवरादयः
तुभ्यं नमस्ते स्वविशक्तदृष्ट्ये सर्वात्मने सर्वधियां च साक्षिणे गुणप्रवाहो यमविद्यया कृतः प्रवर्तते देव नृतीयगात्मसु अग्निर्मुखं ते निरङ्घ्रीक्षणं सूर्यो नभो नाभिरथो दिशः श्रुतिः द्योहोकं सुरेन्द्रास्तव बाहवोर्णवाः कुक्षिर्मरुत्प्राण बलं प्रकल्पितं रोमाणि वृक्षो सदयः शिरोरुहा मेघा परस्यास्थिनखानि तेन्द्रयः निमेषणं रात्र्यहति हनि प्रजापति मेढ्रस्तु वृष्टिस्त्ववीर्यमिष्यते त्वयव्यवात्मन पुरुषे प्रकल्पिता लोका सपाला बहुजीव सकला यथा जले सज्विहते जलोकशो ओप्यं दुम्बरे वा मशका मनोमये यानि यानि हरूपाणि क्रीडनार्थ बिभर्षिः तेरामृष्टशुचो लोका मुदा गायन्ति ते वश नमः कारणमस्याय प्रलयाब्धिचराय च हयशिष्णे नमस्तुभ्यं मधुकेटभभृत्यवे अकुपाराय बृहते नमो मन्दरधारिणे क्षित्युद्वारविहाराय नमः सुकरमूर्तये नमस्तेऽद्भुतसिंहाय साधुलोकभयापः वामनाय नमस्तुभ्यं क्रान्तत्रिभुवनाय च नमो भृगूणां पतये दप्तक्षत्रवनिच्छिदे नमस्ते रघुवर्याय रावणान्तकाराय च नमस्ते वासुदेवाय नमः संकर्षणाय च प्रद्युम्नाय निरुद्धाय सात्वतां पतये नमः नमो बुद्धाय शुद्धाय दैत्यदानवमोहिने म्लेच्छाप्राय क्षत्रहन्त्रे नमस्ते कल्किरूपिणे भगवञ्जीवलोकोऽयं मोहितस्त्व माययाहं ममेत्य सद्ग्राहो भ्राम्यते कर्मवर्त्मसु अहं चात्मात्मजागार दारार्थस्वजनादिषु भ्रमामि स्वप्नकल्पेषु मूढः सत्यधिया विभो अनित्यानात्मदुःखेषु विपर्ययमन्तिर्व्यहं द्वन्द्वारामस्तमोविष्टो न जाने त्वात्मन प्रियं यथा बुधो जलं हित्वा प्रतिच्छन्नं ददुद्भवे तभ्येति मृगतृष्णावे तद्वत्वाहं परामुखः नोऽस्येऽहं कृपणधिः कामकर्महतं मनः रोब्धुं प्रमाथिभिश्चाक्षैर्हीयमाणमितस्ततः सोऽहं तवाप्यु त्वगतो स्म्यसतां दुरापं तच्चापयं भवदनुग्रहैशं मन्ये पुंसो भवेद्दर्हि संसरणापवर्गस्त्वयज्जनाभ सदुपासनया मतिं स्यात् नमो विज्ञानमात्राय सर्वप्रत्ययहेतवे पुरुषे सप्रदानाय ब्रह्मणेऽनन्तशक्तये नमस्ते वासुदेवाय सर्वभूतक्षयाय च ऋषिकेश नमस्तुभ्यं प्रपन्नं पाहि मां प्रभो इति श्रीमद्भागवते दशमस्कन्धे अक्रूरस्तुति नाम चत्वारिंशोऽध्याय श्रीकृष्णचन्द्रदेव की जय। ॐ गं गणपतये नमः। श्री हयग्रीवस्तोत्रम् ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे स्वतः सिद्धं शुद्धस्फटिकमणिभूभूत् प्रतिभटं सुधासदृचिभिर्द्युतिभिरवदानत्रिभुवनम् अनन्ते स्त्रयन्तेरनुविहितहेशाहलहलं हताशेषावद्यं हयवदनमीडे महिमः समाहारस्माम्नां प्रतिपदमृचां धाम यजुषां लय प्रत्युहानां लहरिवित तीर्बोधजलधे कथादर्पक्षुभ्यत् कथत् ककुलकोलाहलभवं हरस्त्वन्तर्ध्वान्तं हयवदन हेशाहलहल प्राची सन्ध्या काञ्ची दन्तर्निशायाः प्रज्ञादृष्टेरञ्जनश्रीरपूर्वा वक्त्री वेदान् भातु मे वाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः विशुद्धविज्ञानघनस्वरूपं विज्ञानविश्राणनवबद्धदीक्षं दयानिधिं विदेहभृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये अपौरुषेयैरपि वाक्प्रपञ्चे अध्यापिते भृति मदृष्टपारां स्तुवन्नहं मुग्ध इति त्वयैव कारुण्यतो नाथ कटाक्षणीयः दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपदेश्यवाचः स्फुरन्ति सर्वे तव शक्तिलेशे मन्दो भविष्यनियतं विरिञ्चः वाचां निधेर्वाञ्छितभागधेयं दैत्यापनीतान् दयेन भूयोऽपि
अध्यापयिष्यो निगमान्न चेत्त्वं वितर्कडोलां व्यवधूय सत्त्वे बृहस्पतिं वर्तयते यतस्त्वं तेनैव देव त्रिदेशेश्वराणाम् अस्पृष्टडोलायितमाधिराज्यम् अग्नौ समिद्धार्चिसि सप्ततन्तोः आतिस्थवान्मन्त्रमयं शरीरम् अखण्डसारेर्हविषां प्रदानेः आप्यायनं व्योम सदां विधस्ते यन्मूलभिदक्रपतिभावतत्त्वं यात्मूलमाम्नायमहाद्रुमाणां तत्त्वेन जानन्ति विशुद्धसत्त्वाः त्वामक्षरामक्षरमातृकां त्वाम् अव्याकृताद्व्याकृतवानसि त्वं नामानि रूपाणि च यानि पूर्वं संसन्ति तेषां चरमां प्रतिष्ठां वागीश्वरत्वां त्वदुपग्नवाचः मुगेन्दु निष्यन्दविलोभनीयां मूर्तिं तवानन्दसुधाप्रसूतिं विपश्चितश्चेतसि भावयन्ते वेलामुदारामिव दुग्धसिन्धोः मनोगतं पश्यति यस्सदा त्वां मनीषिणां मानसराजहंसं स्वयं पुरोभाव विवादभाजः किं कुर्वते तस्य गिरो यथार्हम् अपि क्षणार्धं कलयन्ति ये त्वाम् आप्लावयन्तं विशदेर्मयूखेः वाचां प्रवाहेरनिवारितेस्ते मन्दाकिनीं मन्दयितुं क्षमन्ति स्वामिन् भवद्या न सुधाभिषेकात् वहन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गवेष्वि वानन्दधूमङ्कुरुरन्तम् स्वामिन् प्रतीचारोदयेन धन्याः त्वध्यानचन्द्रोदयवर्धमानम् अमान्नमान्तन्दपयोधिन्मन्तः पयोभिरक्षणां परिवाहयन्ति स्वेरानुभावास्त्वदधीनभावाः समृद्धवीर्यास्त्वदनुग्रहेण विपश्चितो नाथ तरन्ति मायां वेहारिकी मोहनपिच्चिकां ते प्रानिर्मितानां तप्सां विपाकाः प्रत्यग्रनिश्रेयसम्पदो मे समेधि क्षीरं स्तव पादपद्मे सङ्कल्पचिन्तामणयः प्रणामा विल्लुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां त्वदन्ध्रि राजीवरजःकणानां भूयान् प्रसादो मयि नाथ भूयात् स्फुरन्नृपुरचित्रभानु प्रकाशनिर्धूतमोऽनुषङ्गा पदद्वयीं ते परिचिन्महेन्तः प्रबोधराजीवविभातसन्ध्यां त्वत्किङ्करालकरणोचितानां तय्येव कल्पान्तरपालितानां मञ्जुप्रणादं मणीन्द्रुपुरं ते मञ्जूषिकां वेदगिरां प्रतीमः सञ्चिन्तयामि प्रतिभादशास्तान् सन्दुक्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभं व्याख्यानमुद्रामधुरं करं ते चित्ते करोमि स्फुरिताक्षमालं स्वैवेत्तरं नाथकरं त्वदीयं ज्ञानामृतोदञ्जनलम्पटानां लीलाघटीयन्त्रमिवाश्रितानां प्रबोधसिन्धोररुणेः प्रकाशे प्रवालसङ्कात मिवोद्वहन्तं विभावये देव सपुस्तकं ते वामं करं दक्षिणमाश्रितानां तमांसि भित्त्वा विशदेर्मयूखेः सम्प्रीणयन्तं विदुषस्वकोरान् निशामये त्वां नवपुण्डरीके शरद्वने चन्द्रमिव स्फुरन्तं दिशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचरा कटाक्षा श्रोत्रेषु पुंसाममृतं क्षरन्तीं सरस्वतीं संसृतकामधेनुं विशेष वित्पारिषदेषु नाथ विदग्धगोष्ठीसमराङ्गणेषु जिगीषतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहान् समभ्युपेयाः त्वां चिन्तयन् त्वन्मयतां प्रपन्नः मुद्रणं शब्दमयेन धाम्ना स्वामी समाजेषु समेधिशीय स्वच्छन्दवादा हवबद्धशूरः नानाविधानामगतिं हि कलानां न चापि तीर्थेषु कृतावतार ध्रुवं तवानाथ परिग्रहाय नवं पात्रमहं दयाया अकम्पनीयान्यपनीतिभेदेः अलङ्कृषिर्हृदयं मदीयं शङ्काकलङ्कापगमोज्ज्वलानि तत्त्वानि संयच्छि तव प्रसादात् व्याख्यामुद्रां करसरसिजेः पुस्तकं शङ्खचक्रे बिभ्रं दिन्नं स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लान श्रीरमुतविशदेरसु रंशुभिः प्लावयन्माम् आविर्भूयादनगमैः मामानसेवागधीशः
वागर्थसिद्धिहेतोः पठत हयग्रीवसंस्तुतिं भक्त्या कवितार्किककेशरीणां वेङ्कटनाथेन विरिचितामेताम् इति श्री हयग्रीवस्तोत्रम् अर्पणमस्तु। श्रीकृष्णचन्द्रदेव की जय। ॐ गं गणपतये नमः। श्रीरामस्तोत्रम्। जटायु उवाच अगणितगुणमप्रमेयमाद्यं सकलजगत्स्थितिसंयमादिहेतुम् परमं परमात्मभूतं सततमहं प्रणतोऽस्मि रामचन्द्रं निरवधिसुखमिन्दिराकटाक्षं क्षपितसुरेन्द्रचतुर्मुखादिदुःखं नरवरमनिशं नतोऽस्मि रामं वरदमहं वरचापबाणहस्तं त्रिभुवनकमनीयरूपमीश्वं रविशतभासुरमिहितप्रदानं शरणदमनिशं सुरागमूले कृतनिलयं रघुनन्दनं प्रपद्ये भवविपिन दवाग्निनामधेयं भवमुखदेवतदेवतं दयालुं दनुजपतिसहस्रकोटिनाशं रवितनया सदृशं हरिं प्रपद्ये अविरत भवभावनातिदूरं भवविमुखैर्मुनिभिः सदैव दृश्यं भवजलधिसुतारणाद्रिपोतं शरणमहं रघुनन्दनं प्रपद्ये गिरिसगिरिसुता मनोनिवासं गिरिवरधारिणमिहिताभिरामं सुखरदनुजेन्द्रसेविताङ्घ्रि सुरवरदं रघुनायकं प्रपद्ये परधनपद परदारवर्जितानां परगुणभूषितु भूतिषु तुष्टमानसानां परधनपरदारवर्जितानां परगुणभूतिषु तुष्टमानसानां परहितनिरतात्मनां सुसेव्यं रघुवरमम्बुजलोचनं प्रपद्ये स्मितरुचिरविकासिताननाब्जमतिसुलभं सुरराजनीलनीलं सितजलरुहचारुनेत्रशोभं रघुपतिमिषगुरोर्गुरुं प्रपद्ये हरिकमलजशम्भुरूपभेदा त्वमिह विभासि गुणत्रयानुवृत्तः रिवजलपूरितोदपात्रे शमरपतिस्तुतिपात्रमिषमीडे रतिपतिशतकोटिसुन्दराङ्गं शतपथगोचरभावनाविदूरं यतिपतिहृदये सदा विभातं रघुपतिमार्तिहरं प्रभु प्रपद्ये इत्येवस्तु वस्तस्य प्रसन्नो हृदधृत्तमः उवाच गच्छ भद्रं ते मम विष्णोः परं पदं शृणोति यः इन्द्र इदं स्तोत्रं लिखेद्वा नियतः पठेत् स याति मम सारूप्यं मरणे स्मृतिं लभेत् इति राघवभासितं तदा श्रुतवान् हर्षसमाकुलोद्विजः रघुनन्दनसाम्यमास्थितः प्रययो ब्रह्मसुपूजितं पदम् इति अध्यात्मरामायणे अरण्यकाण्डे अष्टमे सर्गे जटायुकृत श्रीरामस्तोत्रं श्रीरामचन्द्र भगवान की जय। श्री गणेशाय नमः। श्रीकृष्णचन्द्र देव की जय। श्रीकल्की स्तोत्रम् सुशान्तोवाच जय हरे मराधिशसेवितं तव पदाम्बुजं भूरिभूषणं कुरु ममाग्रतः साधु सत्कृतं त्यज ममामते मोहमात्मनः तव वपुर्जगद्रूपसम्पदा विरचितं सतां मानसे स्थितं रतिपतेर्मनोमोहदायकं कुरु विचेष्टितं कामलं पटम् तव यशो जगच्छोकनाशकं मृदुकथामृतं प्रीतिदायकं स्मितसुखे स्थितं चन्द्रवन्मुखं तव करोत्वलं लोकमङ्गलं मम पतिस्त्वयं सर्वदुर्जयो यदि तवा प्रियं कर्मणाचरेत् जहि तदात्मनं शत्रुमुद्यतं कुरु कृपान चेदिद्रगीश्वरं रह महदहम्युतं पञ्चमात्रया प्रकृतिजायया निर्मितं वपु तव निरीक्षणा लीलया जगत्स्थितिलयोदयं ब्रह्मकल्पितं भुवि यन्मरुद्वारि तेजसां राशिभिः शरीरेन्द्रियाश्रिते त्रिगुणया स्वया
मायया विभो कुरु कृपां भवत्सेवनार्थिनां तव गुणालयं नाम पावनं कलिमलापहं कीर्तयन्ति ये भवभयक्षयं तापतापिता मुहुरहो जना संसरन्ति नो तव जपस्सतां मानवर्धनं जिनकुलक्षयं देवपालकं कृतयुगार्पकं धर्मपूरकं कलिकुलान्तकं शं तनोतु मे मम गृहं प्रति पुत्रनतृकं गजरथैर्ध्वजैर्श्यामरैर्धनै मणिवर्षनं सत्कृतिं विना तव पदाब्जयोरशोभयन्ति किं तव जगत्पुषु सुन्दरस्मितं मुखमन्निन्दितं सुन्दराननं यदि न मे प्रियं वल्गुचेष्टितं परिकरोत्वहो मत्युरस्त्विह हयचर भयहरकर हरशरण खरतर वरशरदशबलदमन जय हत परभव भरव भरवरनाशन ससदर सतसम रसभर मदन इति श्रीकल्किपुराणे श्रीसुशान्तकृतं कल्किस्तोत्रम् अर्पणमस्तु श्रीकृष्णचन्द्रदेव।